लक्ष्मीकांतं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भावयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति देव्यैः सवै सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः
विष्णु द्विवो सत्कर्ता सत्कृतः साधु जन्मर्णारायणो नरः असङ्ख्येयो प्रमेयाद्वा विशिष्टशिष्टकृच्युचिः सिद्धार्थसिद्धसङ्कल्पसिद्धिरसिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपदमा वृषोधरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सूर्यो दुर्धरो वाग्मे महेन्द्रो वसुतो वसु नैकरूपो बृहद्रूपशिशिविष्णप्रकाशनः ओजस्तेजो युतिधरप्रकाशात्मा प्रतापनः वृद्धस्रष्टाक्षरो मन्त्रश्चन्द्राशुर्भास्करद्वितिः अमृताशुर्भवो भानो शशबिन्दुसुरेश्वरः औषधम् जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामकामप्रदप्रभुः युगादिगर्जिरावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रैरनन्दयित इष्टो विशिष्टशिष्टैश्च शिखण्डेन उषो वृषः रोदः क्रोधकृत्कर्ता विश्वबाहुर्महेधरः अच्युतप्रदितप्राणः प्राणदो वासवानुजः अपान्वितनिष्ठानमप्रमत्तप्रतिष्ठितः असङ्ख्येयो प्रमेयाद्वा विशिष्टशिष्टकृच्युचिः सिद्धार्थसिद्धसङ्कल्पसिद्धिरसिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपदमा वृषोधरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सूर्यो दुर्धरो वाग्मे महेन्द्रो वसुतो वसु नैकरूपो बृहद्रूपशिशिविष्णप्रकाशनः ओजस्तेजो युतिधरप्रकाशात्मा प्रतापनः वृद्धस्रष्टाक्षरो मन्त्रश्चन्द्राशुर्भास्करद्वितिः अमृताशुर्भवो भानो शशबिन्दुसुरेश्वरः औषधम् जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामकामप्रदप्रभुः युगादिगर्जिरावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रैरनन्दयित इष्टो विशिष्टशिष्टैश्च शिखण्डेन उषो वृषः रोदः क्रोधकृत्कर्ता विश्वबाहुर्महेधरः अच्युतप्रदितप्राणः प्राणदो वासवानुजः अपान्वितनिष्ठानमप्रमत्तप्रतिष्ठितः सन्दः सन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो राजदेव पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्गणेश्वरः अनुकूलशतावर्त पन्नीपद्मनिवेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भशयेनवृतम् महर्भिरुद्धोरुद्धात्मा महाक्षो वरुणद्वयः अतुलशर्वो भीमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिन्वयः वीक्षणो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षो गणो देव श्रीगर्भ परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परब्धि परमस्पष्ट तुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिपदांशेषो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवक्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरुदोक्षुजः ऋतुसुदर्शनकाल परमेष्ठीपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णश्च विष्णो भूर्धर्मयोगो महामकः नक्षत्रणे नक्षत्रे चमक्षामसमीहनः यज्ञैज्यो महेजश्च क्रतुशत्रधृताङ्गतिः सर्वदर्शे मुक्तात्मा सर्वज्ञो ध्यानमुत्तमम् सूक्ष्मसुघोषस्वदस्वृद मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सरो
श्रीरत्नगर्भोधनेश्वर धर्मगुद्धर्मकृद्धर्मेशरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षिणः भवस्तिने सत्त्वस्तस्यो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तमो गोपतिरिवोक्ता ज्ञानगम्यपुरातनः शरीरभूतवृद्धोक्ता कपीन्द्रो भूरिदक्षिणः सोमको मृतपः सोम पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार सात्मदाम्पतिः जीवो विनय साक्षी मुकुन्दो मितविक्रमः अम्भो निधिर्णन्ता त्वामहोदतिशयोन्दकः अजो महारस्वाभाव्यो पिता मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रियशाध्यक्षो महाश्रन्धकृतान्तकुल महावराहो गोविन्द सुषेण कनकाङ्गजे गुह्यो कपिहोगानो गुप्तशङ्करकृताधरः वेदाशाङ्गो युतकृष्णो दृढशङ्करशोचितः वरुणो वारुणो वृक्ष पुष्कराशो महामनाः भगवान् भगहानन्दे वनवाली हलायः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः दिशामा सामगः सामा निर्माणम् भेषजम् विजग सन्न्यासकृच्छमशान्तो निष्ठाशान्तिपरायणः सुभागशान्तिरस्रष्टा कुमुदः कुमलेशयः रोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्समक्ष श्रीवास श्रीमति श्रीमताम्बरः श्रीरश्रीश श्रीनिवास श्रीनिधि श्रीनिवामनः श्रीधर श्रीकरश्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्यर्तिर्छिन्नसंशयः उदीर्णः सर्वतश्चक्षुर्गणेशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालने मिनिहावीर शौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिहा हरिः कामदेव कामपाल कामीकान्तकृतागमः अनिर्देश उर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायजवा महायज्ञो महाहविः सव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णपूरयः पुण्यपुण्यकीर्तिर्नामयः मनोजवस्तीर्थतरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गते सत्कृते सत्ता सद्भूते सत्परायणः शूरसेनो यजुश्रेष्ठः सन्निवास सुयामनः भूतावासो वासुदेवः सर्वासु चिरयो नरः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्नित्यमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशतानः एकोनैकसमकप्यम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमशून्यो धृताशीरचलश्चलः अमाने मानदो मान्यो लोकस्वामी त्रिलोकधृग सुमेधामेधयो धन्य सत्यमेधाधराधरः तेजोरुषो श्रुतिधरः सर्वशस्त्रकृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाध्वजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्
सन्तु सन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसः श्रृङ्गे जयन्तः सर्वविद्यै सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोमृतमपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजिः शत्रुतापणः जग्रोधो दुर्वरोश्वस्तश्चानुराधनिषोधनः सहस्राजे सप्तजिह्वः सप्तयधा सप्तवाहनः अमरुनिर्णलोचिन्यो भयकृद्भयनाशनः अनुर्बृहद्वृषस्तूलो गुणगुणनिर्गुणो महान् अधृतस्वधृतस्वासय प्रागंशो वंशवर्धनः भारभद्रदितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षामसुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता नमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियारोहप्रियकृत्प्रीतिवर्धनः विहाय स गतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकयोग्रयः हरिर्विण्यः सदा महर्षैलोकाधिष्ठानमद्भुतः सनातनतमकपिलकपिलग्रयः स्वस्तिरस्वस्तिगुस्वस्ति स्वस्तिमुक्स्वस्तिदक्षिणः अरोधकुण्डलीचक्रे विक्रमुर्यशासनः शब्दादिकशब्दसः शिशिरशर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणावरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उद्दारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तनोपोऽनन्तश्रीर्जितमञ्जुर्भयावः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारणीयो धाता पुष्पः स प्रजागरः उर्भृगसत्पदाचार प्राणः प्रणवपणः रमाणम् प्राणविरय प्राणवृत्प्राणजीवनः तत्त्वम् तत्त्वविवेकात्मा जन्ममृत्युजरादिवः गुर्भवस्वस्तरुस्तारः सविता प्रमितामः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्यज्ञकृद्यज्ञी यज्ञभृग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोगे स्वयं जातो वैकारः सामगायनः देवकेनन्दनः स्रष्टा यदेशः पापनाशनः शङ्खभृन्नन्दके चक्रे शारद्धन्वागदाधरः रथाङ्गपाणिलक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति ॐ सहनावतु सहनौ भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै सच्चिदानन्द सद्गुरु साईनाथ महाराज की जय ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यं एकं नित्यं विमलमचलं सर्वधि साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं त्वन्नमामि सद्गुरु साईनाथ देवताभ्यो नमः सकलोपचारार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः ब्राह्मणोऽस्य मुखमासीद् बाहो राजन्याकृतः
पूरो तदस्य यद्वैषः पद्भ्यागुं शोद्र अजायत धूपं समर्पयामि दीपं दर्शयामि चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वाजुश्च प्राणश्च मुखादग्निरजायत दीपं समर्पयामि अथ नैवेद्यं निवेदयामि चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्य पात्र निधाय गायत्रीमन्त्रेण पात्रं प्रोक्षयेत् सत्यन्त्वर्थेन प्रसिञ्चामि धेनुमुद्रां प्रदर्शयेत् ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः मध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि करोद्वर्तनार्थे चन्दनं समर्पयामि सद्गुरु साईनाथदेवताभ्यो नमः आरार्तिक्यदीपं दर्शयामि शिर्डिमाझे पंढरपुर साई बाबा रमावर साई बाबा रमावर शुद्ध भक्ति चंद्रभागा भाव पुंडलिक जागा भाव पुंडलिक जागा याहो याहो अवधे जन करु बाबा शिवंदन साईं शिवंदन करु बाबा शिवंदन गणु हणे बाबा साई धाम पाव माझे आई पाव माझे आई धाम पाव माझे आई श्री सचानंद सद्गुरु